मङ्गलं भगवान् विष्णुनो मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षः मङ्गलायतनो हरि श्रीधराय मङ्गलं माधवाय मङ्गलं दामोदराय देवाय गोविन्दाय मङ्गलं सर्वमङ्गलमङ्गल्यं नित्यानन्दकरं शुभं जय जनार्दनं हरि सकललोकाधिपं विभुम् अच्युताय मङ्गलम् अनन्ताय मङ्गलं शेषशायी हरये नारायणाय मङ्गलं शुभं करोति कल्याणम् आरोग्यं धनसम्पदा विष्णोस्मरणमात्रेण हरिर्दुःखनाशये सर्वमङ्गलमङ्गल्यं नित्यानन्दकरं शुभं जय जनार्दनं हरि सकललोकाधिपं विभुम् सर्वमङ्गलमङ्गल्यं नित्यानन्दकरं शुभं जय जनार्दनं हरि सकललोकाधिपं विभुम् सकललोकाधिपं विभुम् मङ्गलं भगवान् विष्णुनो मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षः मङ्गलायतनो हरि श्रीधराय मङ्गलं माधवाय मङ्गलं दामोदराय देवाय गोविन्दाय मङ्गलं सर्वमङ्गलमङ्गल्यं नित्यानन्दकरं शुभं जय जनार्दनं हरि सकललोकाधिपं विभुम् अच्युताय मङ्गलम् अनन्ताय मङ्गलं शेषशायी हरये नारायणाय मङ्गलं शुभं करोति कल्याणम् आरोग्यं धनसम्पदा विष्णोस्मरणमात्रेण हरिर्दुःखनाशये सर्वमङ्गलमङ्गल्यं नित्यानन्दकरं शुभं जय जनार्दनं हरि सकललोकाधिपं विभुम् सर्वमङ्गलमङ्गल्यं नित्यानन्दकरं शुभं जय जनार्दनं हरि सकललोकाधिपं विभुम् सकललोकाधिपं विभुम्
मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षः मङ्गलायतनो हरि श्रीधराय मङ्गलं माधवाय मङ्गलं दामोदराय देवाय गोविन्दाय मङ्गलं सर्वमङ्गलमङ्गल्यं नित्यानन्दकरं शुभं जय जनार्दनं हरि सकललोकाधिपं विभुम् अच्युताय मङ्गलम् अनन्ताय मङ्गलं शेषशायी हरये नारायणाय मङ्गलं शुभं करोति कल्याणम् आरोग्यं धनसम्पदा विष्णोस्मरणमात्रेण हरिर्दुःखनाशये सर्वमङ्गलमङ्गल्यं नित्यानन्दकरं शुभं जय जनार्दनं हरि सकललोकाधिपं विभुम् सर्वमङ्गलमङ्गल्यं नित्यानन्दकरं शुभं जय जनार्दनं हरि सकललोकाधिपं विभुम् सकललोकाधिपं विभुम् मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्षः मङ्गलायतनो हरि श्रीधराय मङ्गलं माधवाय मङ्गलं दामोदराय देवाय गोविन्दाय मङ्गलं सर्वमङ्गलमङ्गल्यं नित्यानन्दकरं शुभं जय जनार्दनं हरि सकललोकाधिपं विभुम् अच्युताय मङ्गलम् अनन्ताय मङ्गलं शेषशायी हरये नारायणाय मङ्गलं शुभं करोति कल्याणम् आरोग्यं धनसम्पदा विष्णोस्मरणमात्रेण हरिर्दुःखनाशये सर्वमङ्गलमङ्गल्यं नित्यानन्दकरं शुभं जय जनार्दनं हरि सकललोकाधिपं विभुम् सर्वमङ्गलमङ्गल्यं नित्यानन्दकरं शुभं जय जनार्दनं हरि सकललोकाधिपं विभुम् सकललोकाधिपं